ॐ श्रीकृष्ण परब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। अथ अष्टमोऽध्यायः। अथ अष्टमोऽध्यायः। अक्षरब्रह्मयोगः। अक्षरब्रह्मयोगः। अर्जुन उवाच। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मन्। किं तद्ब्रह्म किमध्यात्मन्। किं कर्म पुरुषोत्तमा। किं कर्म पुरुषोत्तमा। अधिभूतं च किं प्रोक्तम्। अधिभूतं च किं प्रोक्तम्। अधिदैवं किमुच्यते। अधिदैवं किमुच्यते। अधियज्ञः कथं कोत्र। अधियज्ञः कथं कोत्र। देहेऽस्मिन् मधुसूदन। देहेऽस्मिन् मधुसूदन। प्रयाणकाले च कथं। प्रयाणकाले च कथं। ज्ञेयोऽसि नियतात्मभिः। ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच। श्रीभगवानुवाच अक्षरं ब्रह्म परमम्। अक्षरं ब्रह्म परमं। स्वभावोऽध्यात्ममुच्यते। स्वभावोऽध्यात्ममुच्यते। भूतभावोद्भवकरो। भूतभावोद्भवकरो। विसर्गः कर्मसंज्ञितः। विसर्गः कर्मसंज्ञितः। अधिभूतं क्षरो भावः। अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम्। पुरुषश्चाधिदैवतम्। अधियज्ञोऽहमेवात्र। अधियज्ञोऽहमेवात्र। देहे देहभृतां वरा। देहे देहभृतां वरा। अन्तकाले च मामेव। अन्तकाले च मामेव। स्मरन्मुक्त्वा कलेवरम्। स्मरन्मुक्त्वा कलेवरम्। यः प्रयाति समद्भावै। यः प्रयाति समद्भावै। याति नास्त्यत्र संशयः। याति नास्त्यत्र संशयः। येयं वापि स्मरन् भावन्। यय्यं यापि स्मरन् भावन्। त्यजत्यन्ते कलेवरम्। त्यजत्यन्ते कलेवरम्। तन्तमेवैति कौन्तेय। तन्तमेवैति कौन्तेय। सदा तद्भावभावितः। सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च। मामनुस्मरयुध्य च। मय्यर्पितमनो बुद्धिः। मय्यर्पितमनो बुद्धिः। मामे वैश्यस्य संशयम्। मामे वैश्यस्य संशयम्। अभ्यासयोगयुक्तेन। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना। चेतसा नान्यगामिना परमं पुरुषं दिव्यै। परमं पुरुषं दिव्यै याति पार्थानुचिन्तयन्। याति पार्थानुचिन्तयन्। कविं पुराणमनुशासितारम्। कविं पुराणमनुशासितारम्। अणोरणीयां समनुस्मरेद्यः। अणोरणीयां
करणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् सतं परमपुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मनोहृदि निरुध्य च मूर्ध्नाधायात्मनः प्राणम् मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म ओमित्येकाक्षरं ब्रह्मा व्याहरन् मामनुस्मरन् व्याहरन् मामनुस्मरन् यः प्रयात्यजन् देहम् यः प्रयात्यजन् देहम् स याति परमागतिम् स याति परमागतिम् अनन्यचेता सततै अनन्यचेता सततै यो मां स्मरति नित्यशः यो मां स्मरति निश्यतः तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः संसिद्धिं परमागताः संसिद्धिं परमागताः आब्रह्मभुवनाल्लोकाः ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः अहर्यद्ब्रह्मणो विदुः रात्रैयुगसहस्रान्तान् रात्रैयुगसहस्रान्तान् देहोरात्रविदो जनाः देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यः रागमे प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायम्
तद्रामस एवायम् भूत्वा भूत्वा प्रलीयते भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे प्रभवत्यः रागमे परस्तस्मात्तु भावोऽन्यः परस्तस्मात्तु भावोऽन्यः अव्यक्तो व्यक्तात् सनातनः अव्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम् तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते यं प्राप्य न निवर्तन्ते तद्धाम परमं मम तद्धाम परमं मम पुरुषः स परः पार्थ पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालम् प्रयाता यान्ति तं कालम् वक्ष्यामि भरतर्षभ वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः अग्निर्ज्योतिरः शुक्लः षण्मासावुत्तरायणम् षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् षण्मासा दक्षिणायनम् तत्र चान्द्रमसञ्ज्योतिः तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते जगतः शाश्वते मते एकया यात्यनावृत्तिम् एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः अन्यया वर्तते पुनः नैते स्मृति पार्थ जानन् नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीता
श्रीमद्भगवद्गीता सूपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। अष्टमोऽध्यायः।